Oh. ो प्रणम्यासिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यम् आयुःकामार्थसिद्धयेत् प्रथमम् वक्रतुण्डम् च एकदन्तम् द्वितीयकम् तृतीयम् कृष्णपिङ्गाक्षम् गजवक्त्रम् चतुर्दकम् पञ्चमम्लम्बोदरम् च षष्टमम् विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रञ्च तु विनायकम् एकादशीं गणपतिं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पटेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिं करं प्रभो विद्यार्थे लभते विद्यां दनार्थे लभते पुत्रार्धे लभते पुत्रं मोक्षार्थे लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः